रत्नसानुशरासनं रजतादिशृङ्गनिकेतनम् सिञ्चिनी कृतपन्नकेश्वरमच्युदाननसायकम् क्षिप्रदत्तपुरत्रयं त्रिदिवालयैरभिवन्दितम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमा पञ्चपातपपुष्पगन्तपताम्बुजद्वयशोभितम् फाललोचनजातपावकदग्धमन्मथ विग्रहम् कले परं भवनाशनं भवमव्ययम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै य मारणमुख्यचर्मकृतोत्तरीय मलोचनपूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्कसीकरसिक्तशुभ्रजडाथरम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमा शैलराजसुधापरिष्कृतचारुवामकलेवरम् श्वेडनीलगलं परश्वधधारिणं मृगधारिणम् चन्द्रशेखरमाश्रये मम किं करिष्यति कुण्डलीकृतकुण्डलेश्वरकुण्डलं वृषवाहनम् नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्तकान्तकमाश्रितामरपातपं शमनान्तकम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमा भेषजम्भवरोगिणामखिलापदामपहारिणम् दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनम् भुक्तिमुक्तिफलप्रदं सकलाखसङ्खनिबर्हणम् चन्द्रशेखरमाश्रये मम किं करिष्यति वै भक्तवल्सलमर्चितं निधिमक्षयं हरिदं परम् सर्वभूतपतिं परात्परमप्रमेयमनुत्तमम् सोमवारिदभूहुदाशनसोमपानिलखाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै विश्वसृष्टिविदायिनं पुनरेव पालनतत्परम् संहरन्तमभिप्रपञ्चमशेषलोकनिवासिनम् क्रीडयन्तमहर्निशं गणनाथयूतसमन्युतम् चन्द्रशेखरमाश्रये मम किं करिष्यदि वैयमा मृत्युभीतमृगण्डसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र जयप्पडेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगितामखिलार्थसम्पदमातरम् चन्द्रशेखर एव तस्य ददातिमुक्तिमयत्नता इति श्रीचन्द्रशेखराष्टकं सम्पूर्णम्